ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पाञ्चमिकप्रकरणम् अथवा भवनाद्यर्थकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। पाठस्यास्य आरम्भे तत्र प्रथममेव सूत्रम् अस्माभिः पठितं, धान्यानां भवने क्षेत्रे खञ् इति। तत्र भवन्त्यस्मिन्निति भवनम् इति भवनशब्दस्य विशेषः उक्तः। ततः क्षेत्रविशेषः तत्र विवक्षितः भवति इति कृत्वा तत्र उदाहृतं मुद्गानां भवनं क्षेत्रं मौद्गीनम् इति। ततश्च सूत्रम् अस्माभिः पठितं व्रीहिशाल्योर्ढक् इति। नाम तत्र भवने क्षेत्रे नाम व्रीहिशाल्योः भवनं क्षेत्रम् इत्यस्मिन् अर्थे तत्र ढक् प्रत्ययः भवति। व्रैहेयं वृषालेयम् इति रूपद्वयं तत्र अस्माभिः साधितम्। ततश्च तत्र अग्रे अस्माभिः सूत्रं पठितं यवयवकषष्टिकाद्यत् इति। यव अपि च यवक अपि च षष्टिक इति शब्दात् तत्र भवनं क्षेत्रम् इत्यस्मिन् अर्थे षष्ठ्यन्तात् तस्मात् षष्ठ्यन्तात् शब्दात् तत्र यत् प्रत्ययः भवति। यवानां भवनं क्षेत्रं यव्यं, यवक्यं, यवकानां भवनं क्षेत्रं यवक्यं, षष्टिकानां भवनं क्षेत्रं षष्टिक्यम् इति रूपं च अस्माभिः साधितं। ततः परं विभाषातिर्माशोमाभङ्गाणुभ्यः इति सूत्रं पठितं। तत्र विभाषा इति पृथक् पदं भवति, तिलमाशोमाभङ्गाणुभ्यः इति पृथक् पदं भवति। मम ग्रन्थे तावत् संहिता जाता वर्तते, अतः तत्र विभाषा एतदनन्तरम् असंहितां भवन्तः कल्पयन्तु इति मया गतपाठेन उक्तं, परन्तु अधुना तत्र अवधानम् अभूत्, अतः उच्यते। यदि तु असंहितायुक्तः पाठः वर्तते एव, नाम विभाषा एतदनन्तरम् असंहिता अस्ति एव, तर्हि तु चिन्ता नास्ति, तर्हि सः पाठः एव निर्भ्रान्तः। अस्तु, उक्तं यद्वा स्यात्, नाम यत् प्रत्ययः विकल्पेन भवति पक्षे खञ् इत्यपि भवति। तिल्यं तैलीनं, माष्यं माशीणम्, उम्यम् औमीनं, भङ्ग्यं भाङ्गीनम्, अणव्यम् आणवीनम् इत्यादीनि रूपाणि भवनं क्षेत्रम् इत्यस्मिन् अर्थे, तस्य भवनं क्षेत्रम् इत्यस्मिन् अर्थे अस्माभिः साधितानि। तदनन्तरं सर्वचर्मणः कृतः खखयोम् इति सूत्रम् अग्रिमम् अस्माभिः पठितम्। तत्र समासविचारः अपि प्रवृत्तः, असामर्थ्येपि निपातनात् समासः तत्र उक्तः। तत्र सर्वश्चर्मणा कृतः सर्वचर्मीणः इत्येकं रूपं ख प्रत्ययपक्षे साधितं। खञ् प्रत्ययपक्षे तु तत्र सार्वचर्मीणः इति प्रयोगः अस्माभिः साधितः। ततश्च अग्रिमं सूत्रम् अस्माभिः तत्र पठितं यथा मुखसम्मुखस्य दर्शनः खः इति। तत्र यथामुख अपि च सम्मुख इति शब्दात् दर्शनः इत्यस्मिन् अर्थे षष्ठ्यन्तात्, तत्रापि षष्ठ्यन्तात् दर्शनः इत्यस्मिन् अर्थे कप्रत्ययः भवति। सम्यक्। तत्र मुखस्य सदृशं यथा मुखं प्रतिबिम्बम् इति अर्थस्पष्टीकरणं मूले कृतं। तदनन्तरम् उक्तं नाम यथा सादृश्ये तत्र असादृश्ये इत्युच्यते इति कृत्वा निपातनात् असादृश्ये अव्ययीभावः यथा मुखम् इत्यत्र भवति इति उक्तम्। ततश्च तत्र समं सर्वं मुखं सम्मुखं, तत्र समशब्दः एव भवति, तस्यापि निपातनात् अन्त्यस्य अकारस्य लोपः तत्र निपात्यते इति पठितम्।
यथा मुखं दर्शनः यथा मुखीनः इत्येकं रूपं साधितं। सर्वस्य मुखस्य दर्शनः सम्मुखीनः इति च अपरं रूपं तत्र अस्माभिः साधितं। ततः अस्माभिः तत्र अग्रिमं सूत्रं पठितं। तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति। तस्य अर्थः च दृष्टः। सर्वादेः पथ्याद्यन्तात् द्वितीयान्तात् खः स्यात्, खः प्रत्ययः भवति इति तस्य अर्थः च अस्माभिः दृष्टः। सर्वपथान् व्याप्नोति, सर्वपथीन्, सर्वकर्माणि व्याप्नोति, सर्वाङ्गीणः, नैव सर्वाङ्गानि व्याप्नोति, सर्वाङ्गीणः, सर्वकर्माणि व्याप्नोति, सर्वकर्मीणः, सर्वपत्रं व्याप्नोति, सर्वपत्रीणः, सर्वपात्रं व्याप्नोति, सर्वपात्रीणः इति इमानि रूपाणि क्रमशः तत्र अस्माभिः साधितानि। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् अस्माभिः पठिता। तदाह सर्वादेरित्यादिना सर्वपथानिति ऋक्पूरब्धूः इति समासान्तः इति। एवञ्च इदं सूत्रम् अस्माभिः गतपाठे पूर्णतया पठितम्। अधुना तावत् अग्रिमः पाठः आरब्धः भवति। गतपाठस्तु अस्माकं क्रमे प्रथमः पाठः अस्य प्रकरणस्य सम्पन्नः। अधुना पाञ्चमिकप्रकरणस्य अथवा तद्धितेषु भवनाद्यर्थकप्रकरणस्य अस्य द्वितीयः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। समीचीनं। तत्र कथयति सूत्रमस्ति अग्रे। सूत्रं वर्तते आप्रपदं प्राप्नोति इत्येवं सूत्रमग्रिमं वर्तते। तस्य पदपरिचयः प्राप्तव्यः। आप्रपदम्, आप्रपद इति शब्दस्य द्वितीया विभक्तौ तत्र एकवचने इदं रूपं भवति आप्रपदम् इति। प्राप्नोति इति तु क्रियापदं भवति। प्रकृते तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यस्मात् सूत्रात् तत् इति अनुवर्तते। यथा मुखसम्मुखस्य दर्शनः खः इत्यस्मात् च सूत्रात् खः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। तदेवं मनसि कृत्य व्याख्याता सूत्रार्थम् अग्रे कथयति आप्रपदम् इति अव्ययीभावात् द्वितीयान्तात् प्राप्नोति इत्यर्थनम् अव्ययीभावसमासः अत्र वर्तते। आप्रपदम् तच्च द्वितीयान्तमत्र स्वीकृतं वर्तते। यतः अव्ययीभावे तत्र विभक्तिभेदः अथवा विभक्तिविभागः सम्भवति इति अस्माभिः पूर्वं पठितं खलु। तत्र द्वितीयान्तात् प्राप्नोति इत्यर्थे खः स्यात् इत्यर्थः। खः प्रत्ययो भवति इति सूत्रस्य अर्थो भवति। अग्रे कथयति व्याख्याता पदस्य अग्रं प्रपदम् इति। मूले उक्तं खलु पदस्य न पादस्य इत्युक्तं खलु। मूले तु पादस्य इति दृश्यते। पादस्य अग्रं प्रपदम् इति। तर्हि तत्र कोशोदाहरणमपि ददाति। कथयति पादाग्रं प्रपदम् इत्यमरः इति। आप्रपदमिति मूले पश्यन्तु। तस्मिन् तन्मर्यादीकृत्य आप्रपदम् इति। नाम कथयति आङ्मर्यादाविविध्योः इति अव्ययीभावः। आङ् तत्र समर्थेन समस्यते, मर्यादार्थे अभिविध्यर्थे च गम्यमाने। एवं खलु। मर्यादा तेन विना, अभिविधिः तेन सह इति च सामान्येन तत्र अस्माभिः पूर्वम् असकृत् पठितं वर्तते। सम्यक्।
अतः अयमर्थः अत्र ज्ञातः भवति। कः? तन्मर्यादीकृत्य, नाम प्रपदं यद्वर्तते तत् प्रपदं मर्यादीकृत्य आप्रपदम् इति तत्र रूपं सिद्धं भवति। नाम अव्ययीभावस्थः अयं प्रयोगः आङ्मर्यादाभिवृद्ध्योः इत्यनेन सूत्रेण आप्रपदम् इति प्रयोगः सिद्धः भवति। आप्रपद इति शब्दः तत्र अव्ययीभावस्थः वर्तते, तस्मात् द्वितीयान्तात्। तत्र आप्रपदं एवम् आप्रपदं प्राप्नोति इत्यनेन सूत्रेण खप् प्रत्ययः विधीयते। एवं खलु? तर्हि आप्रपद ख स्थाने ईनादेशः, आप्रपद ईन, दकारोत्तरवर्तिनः अकारस्य लोपः, आप्रपद् ईन, आप्रपदीन, सम्यक्। सुप्रत्ययः सस्य रुत्वे विसर्गे सति आप्रपदीनः इति रूपं सिद्धं भवति। पटः इति विशेष्यं तत्र स्वीकृतं वर्तते, नाम वस्त्रं। नाम यद्वस्त्रं पादाग्रं यावत् सम्प्राप्तं भवति, तादृशं वस्त्रं तादृशः पटः आप्रपदीनः अथवा तादृशं वस्त्रम् आप्रपदीनं वस्त्रम् इत्युच्यते। एवं खलु? आप्रपदात् आप्रपदम् इत्यतः पूर्वं पूर्वम् इति भावः। सम्यक्। इति एतावान् विशेषः आप्रपदं प्राप्नोति इति सूत्रगतः भवति। सम्यक्। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रिमं च सूत्रं वर्तते एवं। तत्र उच्यते अनुपदसर्वान्नायानयं भक्षा, क्षन्तव्यः, पुनः पठामि। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु इत्यस्ति अग्रिमं सूत्रम्। अस्य पदपरिचयः प्राप्तव्यः। व्याख्याता कथयति अनुपदसर्वान्न अयानय येषां समाहारद्वन्द्वात् द्वितीया, अर्थात् तत्र अनुपदसर्वान्नायानयम् इति प्रथमं पदं यद् वर्तते तद् पदं द्वितीया विभक्तेः एकवचनान्तं भवति इति। विग्रहं तु व्याख्याता उक्तवान्, वयमपि करिष्यामः। ततः द्वितीयं पदं भवति बद्धा भक्षयति नेयेषु इति द्वितीयं पदं प्रकृते भवति। सप्तम्यन्तं, सप्तमीविभक्तेः बहुवचनान्तम् इदं पदं भवति। विग्रहं पश्यामः। अनुपदञ्च सर्वान्नञ्च अनायनश्च, एवं खलु? अनुपदसर्वान्नायानयनं नैव, अनुपदसर्वान्नायानयम् इति। समाहारद्वन्द्वसमासः अत्र भवति। व्याख्यात्रापि उक्तमेव, येषां समाहारद्वन्द्वात् द्वितीयान्तम् इदं वर्तते इति। ततश्च बद्धा च भक्षयतिश्च नेयश्च, बद्धा भक्षयति नेयाः तेषु बद्धा भक्षयति नेयेषु, अत्र इतरेतरयोगद्वन्द्वः भवति। सम्यक्। प्रकृतसूत्रं प्रति तत्र तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यस्मात् सूत्रात् तत् इत्यस्य अनुवर्तनं भवति। यथा मुखसम्मुखस्य दर्शनः खः इत्यस्मात् सूत्रात् खः इत्यस्य अनुवर्तनं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अत्र अनुवर्तन्ते। व्याख्यात्रापि अग्रे उक्तमेव, बद्धा भक्षयति नेय येषां द्वन्द्वात् सप्तमी इति। एवं खलु? कथयन्नस्ति तिङन्तस्य द्वन्द्वानुप्रवेशः आर्षः इति। बद्धा भक्षयति नेयेषु इति
द्वन्द्वे, अस्मिन् द्वन्द्वे तत्र तिङन्तमपि मध्ये पठितं वर्तते। दृश्यते किल अस्माभिः विग्रहवेलायां तस्य उच्चारणं कृतमेव, भक्षयति इति। तर्हि कथं तिङन्ते तस्य अन्तर्भावः? तिङन्तास्तु न समस्यन्ते खलु इति समासेषु अस्माभिः पठितं, वेदे एव समस्यन्ते इति चेत् प्रकृते आर्षत्वात् तादृशप्रयोगस्य अथवा तादृशतिङन्तस्य तत्र मध्ये प्रवेशः यः वर्तते सः आर्षत्वात् साधुः मन्तव्यः इति भावः। अग्रे कथयति, अग्रे सूत्रार्थं कथयन्नस्ति। अनुपदादिभ्यः, अनुपदादयः त्रयः खलु वर्तन्ते, अनुपद सर्वान्न आनायन आयान अना अयानय इति। तृतीयः शब्दः अयानय इति कथयति। अनुपदादिभ्यः द्वितीयान्तेभ्यः, द्वितीयान्ताः एते सर्वेपि उपेक्षिताः। क्रमात् बद्धादिष्वर्थेषु खः स्यादित्यर्थः। क्रमात् इति अर्थः कुतः लब्धः? यथासङ्ख्यमनुदेशः समानाम् इति परिभाषा द्वारा लब्धः। अनुपदिति द्वितीयान्तात् बद्धा इत्यस्मिन् अर्थे खप् प्रत्ययः, सर्वान्न इत्यस्मात् द्वितीयान्तात् भक्षयति इत्यस्मिन् अर्थे खप् प्रत्ययः, अयानय इति शब्दात् नेय इत्यस्मिन् अर्थे खप् प्रत्ययः भवति इति सूत्रस्य अर्थः। यथासङ्ख्यमनुदेशः समानाम् इति परिभाषां पुरस्कृत्य अस्माभिः ज्ञातः भवति। समीचीनम्। एतावदुक्त्वा अग्रे उदाहरणप्रस्तुतिः क्रियमाणा वर्तते ग्रन्थकारेण, व्याख्यात्रा च। आदौ तत्र विशेषं कञ्चन कथयन् अस्ति। अनुरायामे सादृश्ये वेति, मूले उक्तम्। अनुः आयामे सादृश्ये, अनुपदमित्यत्र यः अनु इति प्रयुक्तः सः आयामार्थे अथवा सादृश्यार्थे प्रयुक्तः इति पदं यत् प्रयुक्तं तद् आयामे अथवा सादृश्यार्थे प्रयुक्तं वर्तते इति भावः। कथयति, आद्ये नाम आयामार्थे, अर्थद्वयमुक्तं खलु, आयामे सादृश्ये च, तत्र आद्ये नाम आयामार्थे यस्य च आयामः इति अव्ययीभावः। एवं खलु, यस्य च आयामः इति च सूत्रम् अस्माभिः अव्ययीभावप्रकरणे विस्तरेण पठितम्। अग्रे कथयति, द्वितीये सादृश्ये अव्ययीभावः। एवं खलु, द्वितीयः नाम सादृश्यार्थः अपि उक्तः खलु, तत्र सादृश्ये अव्ययं विभक्ति इत्यनेन सादृश्यार्थे अव्ययीभावः अस्ति इति मन्तव्यं। सम्यक्। अग्रे व्याख्याता इङ्गितं करोति, अनुपदं बध्येति। मूले पश्यन्तु, अनुपदं बद्धा, अनुपदीना उपानत् इति कथयति। क्रियाविशेषणत्वात् द्वितीया, नाम अनुपदं बद्धा इति वर्तते खलु। अस्मिन् उदाहरणे अनुपदमिति या द्वितीया श्रूयमाणा वर्तते, एवं खलु, तत्र क्रियाविशेषणत्वं नाम क्रियाविशेषणं तद् वर्तते। क्रियाविशेषणानां कर्मत्वं तत्र कर्मत्वात् द्वितीया च अस्माभिः समासेषु विस्तरेण चर्चिता। सम्यक्। अतः क्रियाविशेषणत्वात् द्वितीया तत्र भवति। सम्यक्। अग्रे कथयति, उदाहरति, अनुपदीना उपानत्। एषा उपानत् अनुपदीना वर्तते। एवं खलु, तत्र अनुपद इति शब्दात् खप् प्रत्ययः, तस्य ईनादेशः यस्येति च इत्यनेन अलोपः। तत्रापि अनुपद इति शब्दः द्वितीयान्तः अपेक्षितः इत्यपि स्मर्तव्यं। सम्यक्। अतः अनुपद ईन, अनुपदीन स्त्रीत्वात् नाम बद्धा इति स्त्रीलिङ्गे तत्र गृहीतं वर्तते, कृत्वा स्त्रीत्वात् अदन्तत्वात् टाप् प्रत्ययः अत्र भवति। अतः अनुपदीना इति रूपं तत्र सिद्धं भवति। व्याख्याता कथयति, अर्थं बोधयति। उपानत् इत्यस्य च अर्थं वयं जानीमः एव।
अग्रे स्फोरयति, अर्थम् इतोपि स्पष्टं कुर्वन् अस्ति व्याख्याता। पदसम्बन्धी दैर्घ्योपलक्षितेत्यर्थः इति। नाम पदसम्बन्धी यद्दैर्घ्यं वर्तते तदुपलक्षिता, अर्थात् तत्र यावद्दैर्घ्यं पादयोः वर्तते अथवा पादस्य वर्तते तावदेव दैर्घ्यम् अस्याः उपानः अपि वर्तते। न दीर्घः वर्तते न च पादापेक्षया लघ्वी वर्तते। अतः एषा उपानत् अनुपदीना वर्तते इति भावः। तदेव अग्रे कथ्यते। पदेन सदृशी इति वा, नाम पदेन सदृशी तत्तुल्यपरिमाणा इति यावत्, नाम यावत् परिमाणं पदस्य वर्तते अथवा पादस्य वर्तते तावदेव अस्याः अपि वर्तते उपानः। अतः एषा उपानत् तत्र अनुपदीना उपानत् इत्युच्यते इति भावः। समीचीनम्। ततः तत्र अग्रिमम् उदाहरणं मूले द्रष्टव्यम्। एतत्तु एकम् उदाहरणम्। इदानीं सर्वान्नशब्दात् भक्षयति इत्यस्मिन् अर्थे उदाहरणं साधनीयम्। अनुपदं बद्धः अनुपदीना उपानति मूलेपि उक्तमेव। अग्रे पश्यन्तु किम् अस्ति द्वितीयम् उदाहरणं मूले। सर्वान्नानि भक्षयति सर्वान्नीनो भिक्षुः इति। नाम यत्किमपि अन्नम् अस्मै यच्छामः यदि एषः भक्षयति, कः? भिक्षुः। अतः एषः सर्वान्नीनः भिक्षुः वर्तते। तर्हि सर्वान्न इत्यस्मात् शब्दात् भक्षयति इत्यस्मिन् अर्थे तत्र ख प्रत्ययः भवति। सर्वान्न ख, ईनादेशः, सर्वान्न ईन। तत्र सर्वान्न इत्यत्र अन्ते यः अकारः तस्य लोपः भवति। सर्वान्नीन, ततः सुप्रत्ययः सस्य ऋत्विसर्गे सति सर्वान्नीनः इति प्रयोगः सिद्धः भवति। सम्यक्। ततः अग्रे उदाह्रियते। व्याख्याता किमुच्यते इत्यपि द्रष्टव्यम्। अन्तिम उदाहरणविषये व्याख्याता उच्यमानं वर्तते। अयानय इति मूले पश्यन्तु। मूले आदौ मूलमेव दृष्ट्वा आगच्छामः। किमुच्यते? अयानयः स्थलविशेषः इत्युक्तम्। कीदृशस्थलविशेषः इत्यस्मिन् विषये व्याख्याता कथयन् अस्ति। अतः अयानय इति शब्दः यदि तस्य अर्थः यदि ज्ञातः तत एव तत्र अयानयीनः इत्यस्य शब्दस्यापि अर्थः तत्र स्पष्टः भविष्यति। एवं खलु? तत्र कथयति व्याख्याता। द्यूते शाराणां प्रदक्षिणप्रवर्तनम् अयः। द्यूते शाराः भवन्ति खलु, नाम अक्षविशेषाः, यैः द्यूतक्रीडा क्रीड्यते इति चिन्तयामि। अथवा अर्थान्तरमपि अस्य भवितुमर्हति। सकृत् कोशः द्रष्टव्यः स्यात् अर्थस्य स्पष्टतायै। कल्पद्रुमे तत्र शारशब्दस्य वायुः इति एकः अर्थः, शारम् इति नपुंसकलिङ्गे अपि दृश्यते, करूरवर्णः इति अमरकोशे अपि वर्तते, परन्तु द्यूतसम्बन्धः अत्र वर्तते इति कृत्वा तत्र तदेव, नाम द्यूतक्रीडायाम् उपयुज्यमानः अक्षविशेषः तत्र स्यात् इति अहं चिन्तयामि। अस्तु, तदेव कथयति। अग्रे किं कथयति पश्यामः। द्यूते शाराणां प्रदक्षिणप्रवर्तनम् अयः। नाम अयः नाम कः? तस्य अर्थः उच्यमानः वर्तते। परिवर्तनं, नाम तेषां परिवर्तनविशेषः एव तत्र अयः इत्युच्यते।
परिवर्तनम् अनयः एवं खलु नाम प्रदक्षिणतया तेषां परिवर्तनं यदि क्रियते सः अयः उच्यते प्रसव्यतया यदि परिवर्तनं क्रियते तदा अनयः इत्युच्यते नाम तत्र अयः अनयः इति तेषां शाराणां कश्चन अवस्थाविशेषः वर्तते इति भावः अग्रे कथयति अयसहितः अनयः अयानयः इति अयसहितः अनयः अयानयः इति यत्र अयोऽपि वर्तते अनयोऽपि वर्तते सः कः उच्यते अयानयः इत्युच्यते अयः च कः अनयश्च कः इत्यस्य अर्थः उक्तः एव सम्यक् अग्रे कथयति प्रदक्षिणप्रसव्यगामिनां यस्मिन् युग्मादिपदे स्थितानां परकीयैः शारैः अनाक्रमणं तत्स्थानम् इह अयानयशब्देन लक्षणया उच्यते इत्यर्थः एवं खलु नाम प्रदक्षिणप्रसव्यगामिनां यस्मिन् युग्मादिपदे स्थितानां परकीयैः शारैः अनाक्रमणं नाम अन्यस्य शाराः ये वर्तन्ते तैः आक्रमणं न क्रियते अनाक्रमणम् एव यदि भवति तर्हि तादृशम् अनाक्रमणं यस्मिन् स्थाने भवति तत् स्थानम् अयानयशब्देन प्रकृते लक्षणया उच्यते नाम अत्र सामान्येन सरलतया अवगन्तव्यं चेत् तदेव तत्र द्यूतक्रीडायां कश्चन स्थलविशेषः भवति नाम द्यूतपटः यः द्यूतफलकं यत् पुरतः स्थापितं वर्तते तत्र लघु लघु कोष्ठरूपेण विभागः कृतः वर्तते तत्र कोष्ठकत्वेन कश्चन स्थलविशेषः यः वर्तते सः अत्र अयानयशब्देन लक्षणया उच्यमानः वर्तते इति भावः सम्यक् एतत् सर्वं भाष्ये स्पष्टम् एतादृशाः प्रयोगाः भारतग्रन्थे अर्थात् महाभारतग्रन्थे द्रष्टुं शक्यन्ते अयानय सम्बद्धाः यतः तत्र कौरवेषु पाण्डवेषु द्यूतक्रीडा प्रवर्तते स्म इति सः ऐतिह्यविषयः प्रसिद्धः कश्चन वर्तते एतत् सर्वं भाष्ये स्पष्टम् अर्थात् महाभाष्यग्रन्थे अयानय इति शब्दस्य विषये स्पष्टतया उक्तं वर्तते इति भावः अग्रे कथयति ससहायस्य शारस्य परैर्नाक्रम्यते पदम् असहायस्तु शारेण परकीयेण बाध्यते इति द्यूतशास्त्रमर्यादा पश्यन्तु द्यूतशास्त्रमपि वर्तते तर्हि द्यूतशास्त्रं किं वर्तते तदपि वस्तुतः ज्ञेयं भवति अथवा द्यूतशास्त्रमपि किञ्चन वर्तते इति अपि तत्र वयं एतया पङ्क्त्या ज्ञातुं शक्नुमः एतेन पद्येन वा ज्ञातुं शक्नुमः सम्यक् कथयति विस्तरस्तु कैयटमनोरमादौ अनुसन्धेयः नाम इतोपि विस्तरेण तत्र कैयटेन महाभाष्यस्य व्याख्यात्रा अपि च सिद्धान्तकौमुद्याः व्याख्यात्रा भट्टोजिदीक्षितेन प्रौढमनोरमा इत्याख्यायां स्वरचितायां व्याख्यायाम् उक्तः वर्तते अतः अन्यः विशेषस्तु तत्र अस्माभिः द्रष्टव्यः सम्यक् एवं खलु तत्र कथयति अग्रे तन्नेयः इति नाम तत् सः स्थानविशेषः यः वर्तते द्यूतफलके तं प्रति नेयः यथा नेयार्थः खलु तत्र उक्तः वर्तते सूत्रे तं प्रति नेयः अयानयीनः शारः नाम तदेव अक्षविशेषः सः शारः अयानीयः भवति कथयति अग्रे व्याख्याता तं स्थानविशेषम् अयानयाख्यम् एवं खलु अयानयाख्यः स्थानविशेषः यः वर्तते तं प्रति प्रापणीयः इत्यर्थः इति भावः तर्हि अयानय इति शब्दात् खप्रत्ययः तस्य ईनादेशः यस्य चैत्यनेन अयानय इत्यत्र यकारोत्तरवर्तिनः अकारस्य लोपः अयानयीन सुप्रत्ययः सस्य रुट्विसर्गे सति अयानयीनः इति प्रयोगः पुल्लिङ्गे सिद्धः भवति यतोहि तस्य विशेष्यशब्दः शारः इति
पुल्लिङ्गे वर्तते। अतः व्याख्याता अग्रे कथयति णीयद्विकर्मकः णीयधातुः द्विकर्मकः भवति। यः नयः अनयः इत्यत्रापि वर्तते, पुनः नेयः इत्यत्रापि वर्तते एव, नेयः इति अर्थे अपि वर्तते एव यः धातुः। एवं खलु दुह्याच पचदण्ड इत्यादि कारिकायां वयं णीय इति धातुमपि पठामः। तत्र कारकेषु अस्माभिः पठितं यत् अजां ग्रामं नयति इत्यादि द्विकर्मप्रयोगः अस्माभिः तत्र दृष्टः। एवं खलु कथयति णीयद्विकर्मकः प्रधाने कर्मणि यत् इति। प्रधाने कर्मणि तत्र यत् प्रत्ययः भवति नेयः इत्यत्र। अप्रधाने द्वितीया इति भावकर्मलकारप्रक्रियायां वक्ष्यते। नाम अप्रधानं तु यत् कर्म वर्तते तत्र तु द्वितीया एव भवति इति वयं भावकर्मलकारप्रकरणे अग्रे पठिष्यामः। इति नीधातोः कश्चन विशेषः अत्र उक्तः। यद्यपि अयानयीनः इत्यत्र अयानय इति शब्दात् खप्रत्ययस्य विधानमेव एतत् सूत्रगतस्य विशेषः भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अनुपदसर्वान् नायानयं बद्धः भक्षयति नेयेषु इत्यत्र। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं। तत्र उच्यते परोवरपरं परपुत्रपौत्रमनुभवति इत्यस्ति अग्रिमं सूत्रं। तस्य सूत्रस्य पदच्छेदं वयं कुर्मः। प्रकृतसूत्रे पुनः वदामि, परोवरपरम्परपुत्रपौत्रम् इति प्रथमं पदं वर्तते, द्वितीयान्तं पदं भवति। अनुभवति इति क्रियापदं भवति। सम्यक्। तत्र विग्रहः ज्ञेयः। परोवरञ्च परम्परञ्च पुत्रपौत्राश्च। परोवरपरम्परपुत्रपौत्रं तत् परोवरपरम्परपुत्रपौत्रमिति द्वितीयान्तं भवति। अत्र समाहारद्वन्द्वः अस्माभिः ज्ञेयः। अनुभवति इति तु अनु उपसर्गपूर्वकभूधातोः लटि प्रथमपुरुषस्य एकवचने क्रियापदं भवति, अनुभवति इति। प्रकृते तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यस्मात् सूत्रात् तत् इति अनुवर्तते। यथामुखसम्मुखस्य दर्शनः खः इत्यस्मात् सूत्रात् खः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र उपलभ्यन्ते। सम्यक्। तत्र व्याख्याता सूत्रार्थं कथयन्नस्ति, तत् पश्यन्तु। कथयति परोवरपरम्परपुत्रपौत्र एभ्यः द्वितीयान्तेभ्यः अनुभवति इत्यस्मिन् अर्थे खः स्यात् इत्यर्थः। अत्र खः प्रत्ययः एतेन भवति इति। क्रमशः उदाहरणानि अग्रे सन्ति उच्यमानानि। तत्र परोवरीण इति प्रथमम् उदाहरणं व्याख्याता तत्र इङ्गितं कुर्वन् वर्तते। तत्र मूले किमुक्तं पश्यन्तु। परांश्च अवरांश्च अनुभवति इति परोवरीणः इति। नाम पराः ये वर्तन्ते तान्, अवराः ये वर्तन्ते तान् वा अनुभवति। पूर्वपरावरदक्षिणोत्तरावराधारणी व्यवस्थायां संज्ञायाम् इति जसि परतः
विकल्पेन परे अवरे इत्यपि वक्तुं शक्नुमः प्रथमायां। द्वितीयायां तु परान् अवरान् इत्येव वक्तव्यम्। एवञ्च परांश्च अवरांश्च अनुभवति यः सः परोवरीणः भवति इति भावः। एवं किल? तर्हि तत्र प्रकृते परोवरशब्दः यः वर्तते तस्मात् खप् प्रत्ययः भवति तावदेव। एतेनापि खप् प्रत्ययस्य एव विधानं ख स्यादित्यर्थः इत्युक्तमेव व्याख्यात्र। परोवर ख तस्य ईनादेशः परोवर ईन परोवर इत्यत्र रेफोत्तरवर्तिनः अकारस्य लोपः परोवर ईन णत्वं परोवरीण सुप्रत्ययः सस्य ऋत्वविसर्गे सति परोवरीणः इति रूपं सिद्धं भवति। व्याख्याता कथयति परे च अपरे च परावरे तान् अनुभवति इत्यर्थः। सम्यक्। अवरस्योत्त्वम् इति मूले पश्यन्तु। अवरस्य उत्त्वं निपात्यते। परोवर इत्यस्ति खलु अतः पर अवर अवर इत्यत्र यः अ इति शब्दः वर्तते किल तस्य स्थाने उकारादेशो भवति इत्यर्थः। अतः पर उवर परोवर इति एवं रीत्या निपातनादेव अत्र ओकारः अत्र मध्ये आयाति इति। तद् एते परे एते अवरे इत्येवं रीत्या यः अनुभवति अवरः नाम तद् हीनः अथवा परापेक्षया निकृष्टः न्यूनः अवरः इति यः अनुभवति सः परोवरीणः भवति इति। यथा लोके भवन्ति केचन तादृशः आत्मानं श्रेष्ठं मन्वते अन्येषु च एषः परः एषः अवरः इत्येवं रीत्या परिशीलयन्तः भवन्ति तादृशः परोवरीणः इत्युच्यन्ते। कथयति अग्रे अवरशब्दस्य आदेः अकारस्य ख प्रत्ययसंनियोगेन उत्तरं निपात्यते इत्यर्थः। एवञ्च विग्रहवाक्ये इदम् उत्तरं न भवति। विग्रहवाक्ये तु परांश्च अवरांश्च इत्येव उच्यते। परांश्च उवरांश्च इति वक्तुं न शक्यते। यतः तत्र खप्रत्ययसंनियोगेन एव अथवा खप्रत्यये परतः एव अयम् उकारादेशः अवर इत्यस्य अकारस्य स्थाने निपात्यते इति भावः। ततश्च अग्रे किमुच्यते प्रकृतेरिति मूले पश्यन्तु। प्रकृतेः परं परभावः निपात्यते। नाम ततः पूर्वम् उदाहरणं दत्तं खलु परांश्च तस्य विग्रहोऽपि कृतः पश्यन्तु परांश्च परतरांश्च अनुभवति परम्परीणः इति। परांश्च परतरांश्च अनुभवति यः सः परम्परीणः इति भवति। तर्हि प्रकृते मूलशब्दः कः परपरतरशब्दः भवति खलु मूलशब्दः कः परपरतरशब्दः यत् तत्र परे च परतराश्च परपरतराः तान् अनुभवति तान् अनुभवति पारम्परीणः। तर्हि तत्र तान् अनुभवति नाम परपरतरान् अनुभवति इति खलु भावः। तर्हि तत्र मूलशब्दः कः भवति परपरतरशब्दः भवति। तदेव कथयन्नस्ति परपरतरशब्दात् द्वन्द्वात् नाम तत्र द्वन्द्वस्थः सः शब्दः द्वन्द्वात् खे सति नाम खप्रत्यये परतः तत्र खप्रत्यये परतः सति तत्सन्नियोगेन प्रकृतेः परम्परभावः निपात्यते इत्यर्थः। नाम परपरतर इति शब्दस्य इति प्रकृतिः वर्तते खलु खप्रत्ययस्य अतः परपरतरशब्दस्य समग्रस्य स्थाने एव तत्र परम्परभावः नाम परम्पर इति शब्दः निपात्यते इति भावः। सम्यक्। अतः परम्पर ईन यस्य चैतन्येन अकारलोपः परम्पर ईन परम्परीण णत्वं परम्परीण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति परम्परीणः इति रूपं तत्र सिद्धं भवति।
ये ज्येष्ठाः ज्येष्ठतराः च ये वर्तन्ते तान् अनुभवति इति भावः उदाहरणस्य। अनुभवश्च येन केनापि माध्यमेन भवितुम् अर्हति, कीदृशोऽपि भवितुम् अर्हति प्रसङ्गानुरोधेन। सम्यक् कथयति अग्रे। नन्वेवं सति कल्याणपरम्परा इत्यादौ कथं परम्परा शब्दः? कश्चन विचारः अत्र उच्यमानः वर्तते। मूले यद्यपि अयं विचारः नोक्तः न उक्तः अस्ति तस्य एव सः पूर्वपीठिकाम् अथवा तत्र अवतरणिकान् कथयन् अस्ति। एवं किल, परन्तु तृतीयम् उदाहरणमपि अस्माभिः साधनीयं। ततः परमेव व्याख्यायां तत्र नन्वेवं सति इत्यतः विचारं विमर्शं करिष्यामः। तृतीयम् उदाहरणं वर्तते पुत्रपौत्रान् अनुभवति इति पुत्रपौत्रीणः इति अग्रिमम् उदाहरणं वर्तते। पुत्राणां पौत्राणां च अनुभवं यः करोति सः पुत्रपौत्रीणः भवति। अतः प्रकृते पुत्रपौत्र इत्यस्मात् शब्दात् तत्र ख प्रत्ययः भवति। पुत्रपौत्र ख ईनादेशः, पुत्रपौत्र ईन, अलोपः पुत्रपौत्र ईन, पुत्रपौत्रीण नकारस्य णत्वं भवति पुत्रपौत्रीण, ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति पुत्रपौत्रीणः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे उच्यते उदाहरणानि सम्पन्नानि। अधुना अत्र कश्चन विशेषः विचारः शोधपरकः उपस्थाप्यमानः वर्तते ग्रन्थकारेण। तस्य अवतरणिकायां कथयति व्याख्याता। नन्वेवं सति कल्याणपरम्परा इत्यादौ कथं परम्परा शब्दः? एवं खलु, परम्परा शब्दः कथं वा तत्र प्रयोक्तुं शक्यते? परम्परभावस्य खप्रत्ययसन्नियोगशिष्टत्वादित्यत आह इति। नाम परम्परभावः यः वर्तते सः तु खप्रत्यये परतः एव भवति। परम्परीणः इत्यत्र यः अस्माभिः विहितं रूपसिद्धिः या कृता, तर्हि कल्याणपरम्परा इत्यादिषु तत्र तु खप्रत्ययप्रसङ्गः नास्ति। तत्र परम्परा इत्यत्र परम्पर इति शब्दः कथं श्रूयते? तदेव कथयति। इत्यत आह किमाह परम्परा शब्दस्थिति मूले पश्यन्तु। परम्परा शब्दस्तु अव्युत्पन्नं शब्दान्तरं स्त्रीलिङ्गम् इति। तद्भिन्नं शब्दं भवति, अव्युत्पन्नम्। अन्यः सः शब्दः वर्तते, अपि च स्त्रीलिङ्गे तद् वर्तते। तत्र परम्परादेशप्रसङ्गः अथवा परम्परभावप्रसङ्गः नास्ति। यतः खप्रत्ययप्रसङ्गः तत्र नास्ति। कल्याणपरम्परा इत्यादि एवं किल। कथयति तस्मादेवेति मूले पश्यन्तु। तस्मादेव स्वार्थेषु पारम्पर्यम् इति। नाम परम्परा इति अव्युत्पन्नप्रातिपदिकात् एव इत्यर्थः इति। नाम अतएव पारम्पर्यम् इत्यपि रूपं सिद्धं भवति। स्वार्थे श्यञ् प्रत्ययः विधीयते। एवं खलु। तत्र स्वार्थिकशयः कृते चतुर्वर्णादिगणे वा अस्य शब्दस्य अन्तर्भावः कर्तव्यः स्यात्। अतः स्वार्थिकश्यञ् प्रत्ययद्वारा अत एव पारम्पर्य इति शब्दः अपि सिद्धः भवति। तत्र तु श्यञ् परतः वर्तते, न च ख प्रत्ययः परतः वर्तते। अतः परम्परा इति शब्दः कश्चन पृथक् शब्दः अव्युत्पन्नः तत्र स्त्रीलिङ्गे वर्तते इति भावः। प्रकृते तु खप्रत्ययसंयोगेन परपरतरशब्दस्य स्थाने परम्पर इति भावः निपात्यते। एवं किल। परम्परीणः इति तत्र भवति। तस्य निपातनं
एव खलु अस्माभिः प्रतिपादितम्। एवं निपातनमेव भवति। परोवर परम्पर इति उक्तं खलु मूले, तदेव निपातनम्। अस्तु, कथमिति अग्रे तत्र कश्चन पक्षः पुनः उपस्थाप्यमानः वर्तते। कथं पारोवर्यवदिति पारोवर्यवत् इति कैश्चित् प्रयोगः क्रियते। तत्र व्याख्याता कथयति परावरशब्दात् परश्च अवरश्च, अतः तत्र परावर इति शब्दः यः लब्धः भवति तस्मात् शब्दात् भावे वा स्वार्थे वा षिङ्, नाम भावे सति अपि च स्वार्थे स्वार्थिकषिङ् प्रत्यये वा अवरस्य आदेः उत्वे, एवं खलु। पर अवर, अवर इत्यस्य आदेः उत्वं, पर उवर परोवर, एवं खलु। उत्वे पारोवर्यशब्दात्, तर्हि षैं प्रत्ययः भवति पारोवर षैं आदिवृद्धिः, नैव परोवर इति शब्दः मूले भवति, ततः षैं आदिवृद्धिः पारोवर्य, पारोवर्य इति शब्दः भवति। पारोवर्यशब्दात् मतुपि नपुंसकलिङ्गे पारोवर्यवत् इति साध्यते। तत्र मतुपः यः मकारः तस्य वकारादेशः भवति, तत्सर्वम् अग्रे अस्माभिः पठिष्यते, एवं खलु। तदेव कथयति मतुपि पारोवर्यवदिति कथमित्याक्षेपः, एवं खलु। कुतः आक्षेपः? तदेव आक्षेपस्य कथयति कारणम् उत्वस्य खप्रत्ययसन्नियोगशिष्टत्वादिति भावः। नाम अवरशब्दस्य यद् उत्वं यदस्माभिः तत्र परोवरीणः इत्यत्र दृष्टं, तत्तु खप्रत्ययसन्नियोगे सत्येव निपातितं वर्तते। एवं खलु। कथयति उत्वं दुरूपपादमेव इत्याह, नाम प्रकृते उत्वम् उपपादयितुं न शक्यते। खप्रत्यये परतः उत्वम् अत्र वक्तुं न शक्यते। खप्रत्यये परतः एव परोवर इति इत्यत्र उत्वस्य निपातनं सूत्रकारेण कृतं वर्तते। इत्यत आह असाधुरेवेति, नाम अयं प्रयोगस्तु असाधुः एव। अस्य पारोवर्य इति शब्दस्य साधुत्वं न मन्तव्यम्। सम्यक्। अग्रे कथयति नन्वत्र परोवरेति निर्देशात्, सूत्रे परोवर इति खलु उक्तं, खात् अन्यत्राप्युत्वं किन्न स्यात् इत्यत आह खप्रत्ययसन्नियोगेन एवेति। मूले पश्यन्तु, खप्रत्ययसन्नियोगेन एव परोवरेति निपातनात् इति। अतः खप्रत्ययसंयोगे सत्येव तत्र अवरशब्दस्य उत्वस्य निपातनं क्रियते। अतः परोवरशब्दः खप्रत्यये परतः एव परोवरीणः इति। प्रत्ययान्तरं यदि वर्तते परतः षि इत्यादिकं, तदा तु पारोवर्य इत्यादि प्रयोगाः असाधवः एव। प्रत्ययान्तरसंयोगे उत्वनिपातनम् असाधु एव इति तत्र प्रतिपादितं वर्तते। कथयति अग्रे अत एव भाष्ये परांश्चावरांश्चानुभवति इत्येव विग्रहः दर्शितः इति भावः। परांश्च अवरांश्च इति अवरांश्च अनुभवति इत्येव विग्रहः दर्शितः, अन्यथा परांश्च उवरांश्च इति वा विग्रहं तत्र प्रदर्शयति स्म। शस् प्रत्ययस्य, शस् इति अन्यस्य प्रत्ययस्य सन्नियोगे सत्यपि, यथा परान् इत्यत्र शस् प्रत्ययः वर्तते खलु, तथापि तत्र अवरांश्च इत्येव उक्तम्, उवरांश्च इति तु नोक्तम्। अतः अयं प्रयोगः असाधुरेव, पारोवर्यवत् इति प्रयोगः असाधुरेव वर्तते। तत्र खप्रत्ययसंनियोगे एव तत्र उत्वे सति परोवरीणः इत्यादिषु उत्वयुक्तं रूपं तत्र अस्माभिः ज्ञेयम् इति भावः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। किं सूत्रगतः? परोवरपरम्परपुत्रपौत्रमनुभवति इति सूत्रगतः। अधुना तावत् वयं तत्र अग्रिमं
सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवम्। अवारपारात्यन्तानुकामङ्गामी इति। तत्र पदच्छेदः द्रष्टव्यः। अवारपारात्यन्तानुकामम् इति द्वितीयान्तं भवति, द्वितीयाविभक्तेः एकवचनान्तं भवति। गामी इति प्रथमान्तं भवति, गामिन् इति नकारान्तस्य प्रथमान्तं गामी। सम्यक् विग्रहः द्रष्टव्यः। अवारपारश्च अत्यन्तश्च अनुकामञ्च अवारपारात्यन्तानुकामम् एवं रीत्या तत्र समाहारद्वन्द्वसमासः भवति। सम्यक् प्रकृते तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति इत्यस्मात् सूत्रात् तद् इति अनुवर्तते द्वितीयान्तं। यथामुखसम्मुखस्य दर्शनः खः इत्यस्मात् सूत्रात् खः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र लभ्यन्ते। सम्यक् सूत्रार्थः कर्तव्यः। व्याख्याता कथयति, किं कथयति पश्यन्तु। अवारपार, ततः कथयति अवारपार अत्यन्त अनुकाम एभ्यः गामी इत्यर्थे खः स्यात् इत्यर्थः। गमनकर्ता यः भवति सः गामी इत्यस्मिन् अर्थे खप्रत्ययः स्यात् इति भावः। द्वितीयान्ताः च एते स्वीकर्तव्याः। उदाहरणेषु इतोपि स्फुटीभविष्यति। कथयति अग्रे। गामी इत्यस्य अवश्यं गमिष्यन्नित्यर्थः। लृटा सम्बन्धः भवति, भविष्यत् कालेन सम्बन्धः भवति गामी इति शब्दस्य, एवं खलु। कुतः तत् कथयति अग्रे। किं कथयति चेत् आवश्यकाधमर्णयोर्णिनिः इति णिनिः। घम् गम् इति धातुः णिनिः प्रत्ययः अत्र आवश्यकार्थे भवति इति कथयति। भविष्यदिगम्यादयः इति भविष्यत्कालतः। एतत् सूत्रद्वयमपि अग्रे अस्माभिः पठिष्यते। अतः भविष्यत्कालतः अत्र गामी शब्दस्य ज्ञेया, एवं खलु। अवश्यं गमिष्यन् इति अर्थः भवति गामी इत्यस्य। कथयति बहुलमाभीक्ष्ण्ये इति वा णिनिः। आभीक्ष्ण्यार्थे वा अत्र बहुलत्वेन णिनिः प्रत्ययः वा अत्र अवगन्तव्यः इति भावः। सम्यक् उदाह्रियते। अवारपारीण इति मूले पश्यन्तु। अवारपारङ्गामी अवारपारीणः इत्युच्यते। नाम भविष्यति अवारं वा अवारं पारञ्च गमनं करिष्यति यः सः अवारपारीणः भवति इति भावः। तर्हि प्रकृते अपि तदेव खप्रत्ययः स्यादित्युक्तमेव। अतः अवारपारशब्दात् खप्रत्ययः भवति। अवारपार ख, तस्य स्थाने ईनादेशः। अवारपार ईन यस्य चैतन्येन अलोपः अवारपारि ईन अवारपारीन सुप्रत्ययः अणत्वमादौ भवति। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति अवारपारीणः इति प्रयोगः तत्र सिद्धः भवति। सम्यक् अवारपारं गामी इति विग्रह इत्युक्तमेव। अग्रे कथयति अवारपारशब्दात् विगृहीताद् विपरीतादपि व्याख्यानः। नाम अवारपारशब्दः यथा राष्ट्रावारपारात् खगौ इत्यत्र खलु पठितम् अस्माभिः खप्रत्यये पक्षे। तादृशमेव व्याख्यानम् अत्रापि क्रियते। यद्यपि साक्षात् अत्र तादृशः नियमः तु नोक्तः, परन्तु प्रयोगवशात् अत्रापि तथा प्रयोगाः वर्तन्ते। नाम अवारपार इति समस्तशब्दात् तु खप्रत्ययः भवत्येव, परन्तु विगृहीतादपि विपरीतादपि विगृहीतात् नाम अवारशब्दादपि खप्रत्ययः गामी इत्यस्मिन् अर्थे। अवारीणः पारशब्दादपि खप्रत्ययः गामी इत्यस्मिन् अर्थे द्वितीयान्तात्। पारीणः इति सिद्ध्यति। विपरीतादपि इत्यपि उक्तम्। अतः पारावारशब्दादपि अवारपार इति शब्दात् तु खप्रत्ययः विहितः एव, पारावारशब्दादपि खप्रत्ययः अत्र ज्ञेयः।
अतः पारावार ख तस्य ईनादेशः पारावारीण सुप्रत्ययः सस्य ऋत्विसर्गे सति पारावारीणः इति प्रयोगः अपि तत्र सम्भवति इति तत्र उच्यते। व्याख्यानादेव एवं रीत्या तत्र विगृहीतात् विपरीताच्च तत्र अस्माभिः अत्र प्रत्ययः खप्रत्ययः गामि इत्यस्मिन् अर्थे कर्तव्यः। व्याख्याता अग्रे कथयति तदाह अवारीणः पारीणः इति। अवारपार अत्यन्त अनुकाम अत्यन्तशब्दः द्वितीयः वर्तते खलु, तद्विषये कथयति व्याख्याता। अत्यन्तशब्दोऽत्र भृशवाची, भृशार्थवाचकः अत्यन्तशब्दः अत्र वर्तते, अत्याधिक्यवाचकः अत्यन्तशब्दः अत्र वर्तते इति भावः। तदाह भृशङ्गन्ता इति मूले पश्यन्तु। अत्यन्तङ्गामी अत्यन्तीनः एवं खलु, अत्यन्तशब्दात् खप्रत्ययः तस्य ईनादेशः अत्यन्त ईना, तकारोत्तरवर्जनः अकारस्य लोपः, अत्यन्त ईन अत्यन्तीन सुप्रत्ययः सस्य ऋत्विसर्गे सति अत्यन्तीनः इति प्रयोगः सिद्धः भवति। सम्यक् कथयति भृशङ्गन्ता इति मूले उक्तमेव। अन्तिमम् उदाहरणम् अन्तिमः शब्दः कः अस्ति सूत्रे अनुकाम। तत्र कथयति अनुकाममिति कामः इच्छा, ताम् अनतिक्रम्य नाम इच्छाम् अनतिक्रम्य अथवा कामम् अनतिक्रम्य अनुकामम् इति अर्थः। कथयति पदार्थानतिवृत्तौ अव्ययीभावः, अत्र पदार्थानतिवृत्तौ अत्र अव्ययीभावसमासः वर्तते, अतः अनु अपि पदार्थानुवृत्तौ प्रयुज्यते इति प्रयोगेण एतेन ज्ञायते। सम्यक् तच्च सर्वम् अस्माभिः अव्ययीभावप्रकरणे विस्तरेण पठितं वर्तते। सम्यक् उदाह्रियते मूले अनुकामङ्गामी, इच्छाम् अनतिक्रम्य गन्ता यः सः अनुकामीनः, तर्हि तदेव अग्रे कथयति यथेष्टं गन्ता नाम यथा इच्छा भवति तथा गमनं करोति इति भावः। तर्हि अनुकामशब्दात् खप्रत्ययः ईनादेशः अलोपः, अनुगाम ईन अनुगामीन सुप्रत्ययः सस्य ऋत्विसर्गे सति अनुगामीनः इति प्रयोगः तत्र भवति सिद्धः। सम्यक् इति एतावान् विशेषः अवारपारा अत्यन्तानुकामङ्गामि इति सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः, अग्रिमं सूत्रम् आरभामहे। अग्रिमं सूत्रं वर्तते समान् समां विजायते इति। तत्र सूत्रे द्वे पदे स्तः समान् समाम् इति एवं खलु। तत्र मम पुस्तके मध्ये असंहिता दृश्यते समाम् इति पदानन्तरं। वस्तुतः अत्र संहिता क्रियते चेत् वरं, यतः अस्माभिः प्रयोगः तथा साधनीयः वर्तते। यद्यपि असंहिता पक्षमादाय अपि अग्रे प्रयोगः साधयिष्यते, परन्तु संहिता यदि क्रियते तर्हि वरम् इति भवन्तः अचिरेण ज्ञास्यन्ति। अस्तु, अतः सद्यः वयम् अत्र समां समाम् इति प्रथमं पदं सूत्रस्य मन्यामहे। सप्तम्यन्तमिदं पदं कथं सप्तम्यन्तम् इति चेत् तत् अचिरेण विषयः स्पष्टतां यास्यति। विजायते, विजायते इति वि उपसर्गपूर्वकस्य जनि प्रादुर्भाविति धातोः लटि प्रथमपुरुषस्य एकवचने प्रयोगः भवति, विजायते। सम्यक् तत्र पदच्छेदः केवलः अद्य अस्माभिः अस्य सूत्रस्य दृष्टः वर्तते। अस्मिन् सूत्रे अथवा एतत् सूत्रस्य उदाहरणेषु सन्ति तत्र बहवः विशेषाः, तांश्च विशेषान् वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र
तद्धितेषु पाञ्चमिकप्रकरणस्य अथवा भवनाद्यर्थकप्रकरणस्य अस्य अस्माकं क्रमे द्वितीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।